उपनिषत् मनोहि द्विविधं प्रोक्तं शुद्धं चाशुद्धमेव च अशुद्धं कामसङ्कल्पं शुद्धं कामविवर्जितं मन एव मनुष्याणां कारणं बन्धमोक्षयोः बन्धाय विषयासक्तं मुख्ये निर्विषयं स्मृतिं यतो निर्विषयस्यास्य मनसो मुक्तिरिष्यते अतो निर्विषयं नित्यं मनःकार्यं मुमुक्षुणा निरस्तविषया सङ्गा संनिरुद्धं मनोहृदि यदा यात्यात्मनो यात्यात्मनोभावं तदा तत्परमं पदं तावदेव निरोद्धव्यं यावद्रुधिगतं क्षयं एतज्ज्ञानञ्च ध्यानञ्च शेषो न्यायश्च विस्तरः नैव चिन्त्यं न चाचिन्त्यं न चिन्त्यं चिन्त्यमेव तत् पक्षपातविनिर्मुक्तम् ब्रह्म सम्पद्यते तदा स्वरेण सन्दयेद्योगम् अस्वरं भावयेत्परम् अस्वरेणानुभवेन स्वभावो भावयिष्यते तदेव निष्कळं ब्रह्म निर्विकल्पं निरञ्जनं तद्ब्रह्माहमिति ज्ञात्वा ब्रह्म सम्पद्यते ध्रुवम् निर्विकल्पम् अनन्तं च हेतुदृष्टान्तवर्जितम् अप्रमेयमनादिञ्च यज्ञात्वामुच्यते बुधः न शिरोधो न चोत्पत्तिः न बद्धो न च साधकः न मुमुक्षुर्न वैमुक्ता इत्येषा परमार्दता एक ये चात्मा मन्तव्यो जाग्रत्स्वप्नसुषुप्तिषु स्थानत्रयवेतीतस्य पुनर्जन्म न विद्यते एक एव हि भूतात्मा भूते भूते व्यवस्थितः एकधा बहुधा चैव दृश्यते जलचन्द्रवत् घटसंवृतमाकाश नीयमाने घटे यथा घटोनीयेतनाकाशः तद्वज्जीवो नभोपमः घटवद्विविधाकारं विद्यमानं पुनः पुनः तद्भेदे च न जानाति स जानाति च नित्यसः शब्दमायावृतो नैव तमसो याति पुष्करे भिन्ने तमसि चैकत्वं एक एवानुपश्यति शब्दाक्षरं परं ब्रह्म तस्मिन् क्षणे यदक्षरं तद्विद्वानक्षरं अक्षरं ध्यायेद् यजिचेच्छान्तिमात्मनः द्वे विद्येवेदितव्ये तु शब्दब्रह्म परं च यत् शब्दब्रह्मणि निष्णातः परं ब्रह्माधिगच्छति ग्रन्थमभ्यस्य मेधावी ज्ञानविज्ञानतत्परः पलालमिव ध्यानाद्धीत्यजेद् ग्रन्थमशेषतः गवामनेकवर्णानाम् क्षीरस्याप्येकवर्णता क्षीरवत्पश्यति ज्ञानं लिङ्गिनस्तु गवां यथा घृतमिव पयसि निगूढं भूते भूते च वसति विज्ञानं सततं मनसि मथयितव्यं मनोमन्थानुभूतेन ज्ञाननेत्रं समाधाय चोद्धरे ध्वर्निसत्परं निष्कळं निश्चलं शान्तं तद्ब्रह्माहमिति स्मृतम् सर्वभूताधिवासं च यद्भूतेषु वसत्यपि सर्वानुग्राहकत्वेन तदस्म्यहं वासुदेवः तदस्म्यहं वासुदेव इत्युपनिषत् ॐ सहना भवतु सहनो सह न मनक्तु सः वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहे ॐ शान्ति शान्तिः शान्ति अमृतबिन्दोपनिषत्तु समाप्तम्